अथ श्रीश्यामलादण्डकम्। ध्यानम्। माणिक्यवीणामुपलालयन्तीं मदालसां मञ्जुलवाग्विलासां माहेन्द्रनीलद्युतिकोमलाङ्गीं मातङ्गकन्यां मनसा स्मरामि। चतुर्भुजे चन्द्रकलावतंसे कुचोन्नते कुङ्कुमरागशोणे पुण्ड्रेक्षुपाशाङ्कुशपुष्पबाणहस्ते नमस्ते जगदेकमातः। माता मरकतश्यामा मातङ्गी मदशालिनी कुर्यात् कटाक्षं कल्याणी कदम्बवनवासिनी। जय मातङ्गतनये जय नीलोत्पलद्युते जय सङ्गीतरसिके जय लीलाशुकप्रिये। जय जननी सुधासमुद्रान्तहृद्यन्मणिद्वीपसंरूढबिल्वाटवी मध्यकल्पद्रुमाकल्पकादम्बकान्तारवासप्रिये कृत्तिवासप्रिये सर्वलोकप्रिये। सादरारब्धसङ्गीतसम्भावना सम्भ्रमालोलनीपस्रगाबद्धचूलीसनाथत्रिके सानुमत्पुत्रिके। शेखरीभूतशीतांशुरेखामयूखावलीबद्धसुस्निग्धनीलालकश्रेणिशृङ्गारिते लोकसम्भाविते। कामलीलाधनुःसन्निभभ्रूलता पुष्पसन्दोहसन्देहकृल्लोचने वाक्सुधासेचने। चारुगोरोचना पङ्ककेलीललामाभिरामे सुरामे रमे। प्रोल्लसद्वालिका मौक्तिकश्रेणिका चन्द्रिका मण्डलोद्भासि लावण्यगण्डस्थलन्यस्तकस्तूरिका पत्ररेखा समुद्भूत सौरभ्य सम्भ्रान्त भृङ्गाङ्गना गीत सान्द्रीभवन्मन्द्रतन्त्रीस्वरे सुस्वरे भास्वरे। वल्लकीवादनप्रक्रियालोलतालीदलाबद्धताटङ्कभूषाविशेषान्विते सिद्धसम्मानिते। दिव्यहालामदोद्वेलहेलालसच्चक्षुरान्दोलनश्रीसमाक्षिप्तकर्णैकनीलोत्पले श्यामले पूरिताशेषलोकाभिवाञ्छाफले श्रीफले। श्वेदबिन्दुलसत्फाललावण्यनिष्यन्दसन्दोहसन्देहकृन्नासिका मौक्तिके सर्वविश्वात्मिके सर्वसिद्ध्यात्मिके कालिके। मुग्धमन्दस्मितोदारवक्त्रस्फुरत्फूगताम्बूलकर्पूरकण्ठोद्गरे ज्ञानमुद्राकरे सर्वसम्पत्करे पद्मभास्वत्करे श्रीकरे। कुन्दपुष्पद्युतिस्निग्धदन्तावली निर्मलालोलकल्लोलसम्मेलनस्मेरशोणाधरे चारुवीणाधरे पक्वबिम्बाधरे। सुललितयवनौवनारम्भचन्द्रोदयोद्वेललावण्यदुग्धार्णवाविर्भवत्कम्बुबिम्बोकभृत्कन्दरे सत्कलामन्दिरे मन्थरे। दिव्यरत्नप्रभाबन्धुरच्चन्नहारादिभूषा समुद्योतमानानवद्याङ्गशोभे शुभे। रत्नकेयूररश्मिच्छटापल्लवप्रोलसद्दोलताराजिते योगिभिः पूजिते। विश्वदिङ्मण्डलव्याप्तमाणिक्यतेजस्फुरत्कङ्कणालङ्कृते विभ्रमालङ्कृते साधुभिः पूजिते। वासरारम्भवेलासमुज्जृम्भमाणारविन्दप्रतिद्वन्द्विपाणिद्वये सन्ततोद्यद्दये अद्वये। दिव्यरत्नोर्मिकादिधितिस्तोमसन्ध्यायमाणाङ्गुलीपल्लवोद्यन्नखेन्दुप्रभामण्डले सन्नुताखण्डले चित्प्रभामण्डले प्रोल्लसत्कुण्डले तारकाराजिनीकाशहारावलिस्मेरचारुस्तनाभोगभाराणमन्मध्यवल्लीवलिच्छेदवीचि समुल्लाससन्दर्शिताकार सौन्दर्यरत्नाकरे वल्लकीभृत्करे किङ्करश्रीकरे हेमकुम्भोपमोत्तुङ्गवक्षोजभारावनम्रे त्रिलोकावनम्रे लसद्वृत्तगम्भीरनाभीसरस्तीर शैवालशङ्काकरश्यामरोमावलीभूषणे मञ्जुसम्भाषणे चारुषिञ्चत्कटीसूत्रनिर्भत्सितानङ्गलीलाधनुषिञ्चिनीडम्बरे दिव्यरत्नाम्बरे पद्मरागोल्लसन्मेखलामौक्तिकश्रोणिशोभाजितस्वर्णभूभृत्तले चन्द्रिकाशीतले विकसितनवकिंशुकाताम्रदिव्यांशुकच्छन्न चारूरुशोभापराभूतसिन्दूरशोणायमानेन्द्रमातङ्ग हस्तार्गले वैभवानर्गले श्यामले कोमलस्निग्धनीलोत्पलोद्भासितानङ्गतूणीरशङ्काकरोदारजङ्घालते चारुलीलागते नम्रदिक्पालसीमन्तिनी कुन्तलस्निग्धनीलप्रभापुञ्च सञ्जात दुर्वाङ्कुराशङ्कसारङ्गसंयोग रिङ्खन्नकेन्दुज्ज्वले प्रोज्ज्वले निर्मले प्रह्वदेवेश लक्ष्मीश भूतेश तोयेश वाणीश कीनाश दैत्येश यक्षेश वाय्वग्निकोटीरमाणिक्यसंहृष्ट बालातपोधामलाक्षारसारुण्यतारुण्यलक्ष्मी गृहीताङ्घ्रिपद्मे सुपद्मे उमे सुरुचिरनवरत्नपीठस्थिते सुस्थिते रत्नपद्मासने रत्नसिंहासने शङ्खपद्मद्वयोपाश्रिते विश्रुते तत्र विघ्नेश दुर्गावटुक्षेत्रपालैर्युते मत्तमातङ्गकन्यासमोहान्विते मञ्जुलामेनकाद्यङ्गनामानिते भैरवैरष्टभिर्वेष्टिते देवि वामादिभिः शक्तिभिः सेविते धातृलक्ष्म्यादिशक्त्यष्टकैः संयुते मातृकामण्डलैर्मण्डिते यक्षगन्धर्वसिद्धाङ्गनामण्डलैरर्चिते पञ्चबाणात्मिके पञ्चबाणेन रत्या च सम्भाविते प्रीतिभाजा वसन्तेन चानन्दिते भक्तिभाजां परं श्रेयसे कल्पसे योगिनां मानसे द्योतसे गीतविद्याविनोदातितृष्णेन कृष्णेन सम्पूज्यसे भक्तिमच्छेतसा वेधसा स्तूयसे विश्वहृद्येन वाद्येन विद्याधरैर्गीयसे श्रवणहरणदक्षिणक्वाणया वीणया किन्नरैर्गीयसे यक्षगन्धर्वसिद्धाङ्गनामण्डलैरर्च्यसे सर्वसौभाग्यवाञ्छावतीभिर्वधूभिः सुराणां समाराध्यसे सर्वविद्याविशेषात्मकं चाटुगाथा समुच्चारणाकण्ठमूलोल्लसद्वर्णराजित्रयं कोमलश्यामलोदारपक्षद्वयं तुण्डशोभातिदूरी भवत्किं शुकं तं शुकं लालयन्ती परिक्रीडसे पाणिपद्मद्वयेनाक्षमालामपि स्फाटिकिं ज्ञानसारात्मकं पुस्तकं चङ्कुशं पाशमाबिभ्रती तेन सञ्चिन्त्यसे। तस्य वक्त्रान्तराद्गद्यपद्यात्मिका भारती निःसरेत्। येन वा ध्वंसनादाकृतिर्भाव्यसे तस्य वश्या भवन्ति स्त्रियः पूरुषा, येन वा शातकुम्भद्युतिर्भाव्यसे सोऽपि लक्ष्मीसहस्रैः परिक्रीडते। किन्न सिद्ध्येद्वपुश्यामलं कोमलं चन्द्रचूडान्वितं तावकं ध्यायतस्तस्य लीलासरोवारिधिस्तस्य केलीवनं नन्दनं, तस्य भद्रासनं भूतलं, तस्य गीर्देवता किङ्करी, तस्य चाज्ञाकरी श्रीस्वयम्। सर्वतीर्थात्मिके सर्वमन्त्रात्मिके सर्वयन्त्रात्मिके सर्वतन्त्रात्मिके सर्वचक्रात्मिके सर्वशक्त्यात्मिके सर्वपीठात्मिके सर्ववेदात्मिके सर्वविद्यात्मिके सर्वयोगात्मिके सर्ववर्णात्मिके सर्वगीतात्मिके सर्वनादात्मिके सर्वशब्दात्मिके सर्वविश्वात्मिके सर्ववर्गात्मिके सर्वसर्वात्मिके सर्वगे सर्वरूपे जगन्मातृके पाहि माम् पाहि माम् पाहि माम्। देवि तुभ्यं नमो देवि तुभ्यं नमो देवि तुभ्यं नमो देवि तुभ्यं नमः। इति श्री श्यामलादण्डकं सम्पूर्णम्।